सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु महाविद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सस्वर वेद पाठ की कक्षा में पिछली कक्षा में हमने वागाम्भरिणी सूक्त का उच्चारण किया था और एक मंत्र का अर्थ भी हमने देखा था। तो आज हम ज्ञान सूक्त का उच्चारण करेंगे। इसी को बृहस्पति सूक्त भी कहते हैं। तो ऋग्वेद के दशम मंडल का 71वां सूक्त है ये, और बृहस्पति आंगिरस इसके ऋषि हैं, ज्ञान देवता है और त्रिष्टुप और जगती छंद है इसमें। तो इसका उच्चारण करते हैं। ओम बृहस्पते प्रथमं वाचो अग्रम यत्प्रैरत नामधेयं ददानाः बृहस्पते प्रथमं वाचो अग्रम यत्प्रैरत नामधेयं दधानाः यदेषां श्रेष्ठं यदरिप्रमासीत् प्रेणातदेषां निहितं गुहाविः निहितं गुहाविः बृहस्पते प्रथमं वाचो अग्रम यत्प्रैरत नामधेयं दधानाः यदेषां श्रेष्ठं यदरिप्रमासीत् प्रेणा यदरिप्रमासीत् प्रेणा
निहितं गुहाविः गुहाविः बृहस्पते प्रथमं वाचो अग्रम यत्प्रैरत नामधेयं दधानाः यदेषां श्रेष्ठं प्रमासीत् प्रेणा तदेषां निहितं गुहाविः बृहस्पते प्रथमं वाचो अग्रम यत्प्रैरत नामधेयं दधानाः यदेषां श्रेष्ठं प्रमासीत् प्रेणा तदेषां निहितं गुहाविः सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत अत्र सखायः सख्यानि जानते भद्रैषां लक्ष्मीर्निहिताधिवाची लक्ष्मीर्निहिताधिवाची सक्तुमिव तित उना सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत अत्र सखाय सख्यानि जानते अत्र सखाय सख्यानि जानते भद्रैषां लक्ष्मीर्निहिताधिवाची सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत
वाचमक्रत अत्र सखायः सख्यानि जानते भद्रैषां लक्ष्मीर्निहिताधिवाची यज्ञेन वाचः पदवीयमायन्ताम् अन्वविन्दन् ऋषिषु प्रविष्टाम् यज्ञेन वाचः पदवी यज्ञेन वाचः पदवीयमायन्तम् यज्ञेन वाचः पदवीयमायन्ताम् अन्विन्दन् ऋषिषु प्रविष्टाम् अनु अविंदन है ना ये, तो ताम तक एक बार बोलो, अन्वविंदन ऋषिषु प्रविष्टाम ये एक बार बोलो। यज्ञेन वाचः पदवीयमायन्ताम् अन्वविन्दन् ऋषिषु प्रविष्टाम् तामाभृत्या व्यदधु मा अनुस्वार तामाभृत्या व्यदधुः तामाभृत्या व्यदधुः पुरुत्राताम् सप्तरेभा अभिसन्नवन्ते यज्ञेन वाचः पदवीयमायन्ताम् अन्वविन्दन् ऋषिषु प्रविष्टाम् तामाभृत्या व्यदधुः पुरुत्रा तां सप्तरेभा अभिसन्नवन्ते उत त्वपश्यन्न ददर्श उत त्वपश्यन्न ददर्श वाचमुत त्वं शृण्वन्न शृणोत्येनाम् उत त्वपश्यन्न ददर्श ये दोनों ही अनुस्वार हैं। उत त्वपश्यन्न ददर्श वाचमुत त्वं शृण्वन् न शृणोत्येनाम्
उतत्वपश्यन्न ददर्श वाचमुतत्त्वम् उतत्त्वः शृण्वन्न शृणोत्येनाम् उतत्त्वपश्यन्न ददर्श वाचमुतत्त्वः शृण्वन्न शृणोत्येनाम् उतो त्वस्मै तन्वम् विसस्रे जायेव पत्य उशती सुवासाः सुवासाः उतत्त्वपश्यन्न ददर्श वाचमुतत्त्वः शृण्वन्न शृणोत्येनाम् उतो त्वस्मै तन्वम् विसस्रे जायेव पत्य उशती सुवासाः उतत्त्वं सख्ये स्थिरपीतमाहुर्नैनम् हिन्वन्त्यपि वाजिनेषु उतत्त्वसख्ये स्थिरपीतमाहुर्नैनम् हिन्वन्त्यपि वाजिनेषु हिन्वन्त्यपि वाजिनेषु उतत्त्वसख्ये स्थिरपीतमाहुर्नैनम् हिन्वन्त्यपि वाजिनेषु अधेन्वा चरति माययैष वाचं शुश्रुवाम् अफलामपुष्पाम् अफलामपुष्पाम् उतत्त्वं सख्ये स्थिरपीतमाहुर्नैनम् हिन्वन्त्यपि वाजिनेषु अधेन्वा चरति माययैष वाचम् शुश्रुवाम् अफलामपुष्पाम् उतत्त्वं सख्ये स्थिरपीतमाहुर्नैनम्
उतत्वं सत्ये स्थिरपीतमाहुर्नैनम् हिन्वन्त्यपि वाजिनेषु अधेन्वाचरति माययैष वाचम् माययैष वाचं शुश्रुवाम् अफलामपुष्पाम् यस्तित्याज सचिविदम् सखायम् न तस्य वाच्यपि भागो अस्ति यस्तित्याज सचिविदम् सखायं न तस्य वाच्यपि भागो अस्ति यस्तित्याज सचिविदं सखायम् यस्तित्याज सचिविदं सखायम् न तस्य वाच्यपि भागो अस्ति यदि शृणोत्यलकम् शृणोति न हि प्रवेद सुकृतस्य पन्थाम् यस्तित्याज सचिविदं सखायम् न तस्य वाच्यपि भागो अस्ति यदि शृणोत्यलकम् शृणोति न हि प्रवेद सुकृतस्य पन्थाम् अक्षणवन्तः कर्णवन्तः अक्षण्वन्तः कर्णवन्तः सखायो मनोजवेश्वसमा बभूवुः अक्षणवन्तः कर्णवन्तः सखायो मनोजवेश्वसमा बभूवुः आदग्नास उपकक्षास आदग्नास उपकक्षास उत्वे हृदा इव स्नात्वा
उत्वेददृश्रे अक्षण्वन्तः कर्णवन्तः सखायो मनोजवेश्वसमा बभूवुः आदघ्नास उपकक्षास उत्वे हृदा इव स्नात्वा उत्वेददृश्रे अक्षण्वन्तः कर्णवन्तः सखायो मनोजवेश्वसमा बभूवुः आदघ्नास उपकक्षास उत्वे हृदा इव स्नात्वा उत्वेददृश्रे हृदा तष्टेषु मनसो जवेषु हृदा तष्टेषु मनसो जवेषु यद्ब्राह्मणा संयजन्ते सखायः हृदा तष्टेषु मनसो जवेषु यद्ब्राह्मणः संयजन्ते सखायः अत्राहत्वम् विजहुर्वेद्याभिरोह अत्राहत्वम् विजहुर्वेद्याभिरोहः विजहुर्वेद्याभिरोह ब्रह्माणो विचरन्त्युत्वे ब्रह्माणो विचरन्त्युत्वे हृदा तष्टेषु मनसो जवेषु यद्ब्राह्मणा संयजन्ते सखायः